वीरः हनूमान् इन्द्रजिता कृतः होमः हनूमान् पर्वतानां मध्ये ओषधीनाम् अन्वेषणं कृतवान् तेषु पर्वतेषु बहूनि सस्यानि आसन सर्वाणि सस्यानि समानानि आसन अतः संजीवनी सस्यादीनि कानि इति ज्ञातुं न शक्तवान् त्वरया तानि सस्यानि नेतव्यानि आसन् किन्तु तानि कानि इत्येव न ज्ञायते आत्मनः असहायकताम् स्मरन् क्रुद्धः क्रुद्धः अभवत् सः सः पर्वतम् एव उत्पाट्य हस्तेन गृहीतवान् ततः निर्गतवान् महान्तम् पर्वतम् उन्नीय आगच्छन्तम् हनुमन्तम् दृष्ट्वा सर्वे वानराः नितराम् सन्तुष्टाः सन्तोषभरणेन ते कूर्दनं कृतवन्तः नृत्यं कृतवन्तः च वानराणां सिंहनादः सर्वत्र व्याप्तः एतत् दृष्ट्वा हनुमान् स्वयम् अपि हूङ्कारम् कृतवान् ततः अनतिकाले सः अधः आगतवान् पर्वतशिखरम् एकत्र संस्थाप्य हनुमान् वानरप्रमुखान् नमस्कृतवान् विभीषणम् आलिङ्गितवान् च

तेषाम् शरीराणाम् व्रणादयः सर्वे उपशान्ताः एवम् वानरपक्षीयाः मृताः सर्वे सजीवाः जाताः किन्तु औषधीसस्यानाम् प्रभावतः राक्षसाः तु न उज्जीविताः तत्र कारणम् अपि आसीत् रावणः इच्छति स्म यत् मत्पक्षीयाः कति मृताः इति अन्ये न जानीयुः इति अतः सः मृतानां राक्षसानां शरीराणि समुद्रे क्षिपति स्म अतः अमूल्यानाम् ओषधिसस्यानाम् समर्पकम् प्राप्य अपि राक्षसपक्षेण कोऽपि लाभः न प्राप्तः यदा ओषधिसस्यानाम् आवश्यकता समाप्ता तदा जाम्बवान् सूचितवान् यत् पर्वतशिखरम् स्वस्थाने स्थापयित्वा आगच्छतु इति तदनुगुणम् हनुमान् स्वस्थाने स्थापयित्वा रामलक्ष्मणयोः समीपम् आगतवान् तदा सु हनुमन्तम् अतः रावणः इदानीं युद्धार्थं न आगच्छति एव मम तु विचारः यत् अद्य रात्रौ बलशालिनः वानरवीराः लङ्काप्रवेशम् कुर्युः इति सूर्यास्तः जातः सर्वत्र अंधकारः अपि प्रसृतः वानरवीराः दीपान् गृहीत्वा लङ्काम् प्रतिगतवन्तः लङ्काद्वारे रक्षणार्थं स्थिताः राक्षसभटाः वानरसेनां दृष्ट्वा नितरां भीताः ततः पलायितवन्तः च इदानीं वानरवीराणां अवरोधारः एव नासन्ति ते नगरद्वाराणि भवनानि च अग्निना दहन्तः अग्रे गतवन्तः एवं बहूनि गृहाणि दग्धानि अभवन् गृहस्य अन्तः स्थितानि अमूल्यानि वस्तूनि अपि दग्धानि अभवन् बहवः राक्षसाः अपि दग्धाः जाताः वानराणां हर्षध्वनिना राक्षसानाम् आत्तनादेन स च प्रदेशः व्याप्तः एतावता राक्षससेना वानरवीरान् सम्मुखीकर्तुं सिद्धा जाता किन्तु तया एतत् सन्दर्भे लङ्कायाः अन्तः एव शत्रुः सम्मुखीकरणीयः आसीत् भवन्तः रावणभवनस्य समीपं गत्वा राक्षसान् सम्मुखीकुर्वन्तु इति वानरवीरान् आज्ञापितवान् सुग्रीवः तदनुगुणं वानरवीराः रावणभवनस्य समीपम् गत्वा युद्धं कृतवन्तः स्वभवनस्य पुरतः स्थित्वा युद्धं कुर्वतः वानरवीरान् दृष्ट्वा रावणः नितरां क्रुद्धः जातः सः कुम्भकर्णपुत्रौ कुम्भम् निकुम्भं च युद्धार्थम् प्रेषितवान् ताभ्यां सह यूपाक्षम् शोणिताक्षम् प्रजङ्घम् कम्परं चापि प्रेषितवान् सः उभयपक्षीयाः अपि उत्साहेन युद्धं कृतवन्तः अङ्गदः कम्पनं नीलया मारितवान् ततः शोणिताक्षस्य हस्ते स्थितं खड्गं बलात् आकृष्य तेनैव खड्गेन तं संहृतवान् एवम् राक्षसवीरद्वयं संहृत्य अन्यान् संहर्तुं सः अग्रे गतवान् प्रजङ्घः अपि तेन मारितः ूपाक्षम् मैन्दः यमसदनम् प्रेषितवान् कुम्भेन सह युद्धम् कुर्वन् अङ्गदः मूर्छाम् गतवान् एतत् ज्ञात्वा रामः अङ्गदस्य साहाय्यार्थम् जाम्बवादीन् प्रेषितवान् किन्तु कुम्भः तथा बाणवर्षणम् करोति स्म यत् बाणभित्तिम् भित्त्वा अग्रे गन्तुम् कोऽपि न शक्तवान् एतत् दृष्ट्वा सुग्रीवः अग्रे आगत्य कुम्भस्य बाणान् छिन्दन् समीपम् गतवान् सः कुम्भस्य धनुः बलात् आकृष्य विच्छिद्य क्षिप्तवान् ततः सुग्रीव कुम्भयोः बाहुयुद्धम् आरब्धम् एतस्मिन् युद्धे कुम्भः यमलोकं गतवान् सहोदरस्य मरणं श्रुत्वा निकुम्भः क्रुद्धः सन् परिघायुधं परितः भ्रामयन् अग्रे आगतवान् अभिमुखम् दृष्टं हनुमन्तम् उरसि प्रहृतवान् एतेन तत् परिघायुम् छिन्नम् सत् अधः अपतत् किन्तु हनुमता तु महती वेदना अनुभूता एतेन क्रुद्धः हनुमान् मुष्ट्या निकुम्भस्य उरसि प्रबलं प्रहारं दत्तवान् एतेन मुष्टिप्रहारेण निकुम्भः रक्तं वमन् मूर्छाम् प्राप्य अधः अपतत् क्षणाभ्यन्तरे सः पुनरपि सचेतनः सन् उत्थाय हनुमतः उपरि आक्रमणं कृतवान् तदा हनुमान् महत् रूपं प्राप्य निकुम्भं गले गृहीत्वा उन्नीय परितः भ्रामितवान् अन्ते शिरः शरीरात् पृथक्कृत्य अक्षिपत् च एवम् निकुम्भस्य वधः जातः कुम्भ निकुम्भयोः मरणं श्रुत्वा रावणः अश्रूणि श्रावितवान् ततः सः खरस्य पुत्रं मकराक्षं युद्धार्थं प्रेषितवान् रणरङ्गम् आगतः मकराक्षः रामेण हतः अभवत् एतां वार्तां श्रुत्वा क्रुद्धः रावणः इन्द्रजितम् आहूय आज्ञापितवान् यत् भवान् त्वरया रणरङ्गं गच्छतु इति जित् एतत् अङ्गीकुर्वन् होमम् कर्तुं यागभूमिम् गतवान् एतत् दृष्ट्वा तत्रत्याः राक्षसस्त्रियः ऋत्विजाम् धरणार्थं रक्तवर्णीयानि आनी, वस्त्राणि आनीतवत्यः इन्द्रजिता क्रियमाणः होमः नितराम् विचित्रः आसीत् तत्र दर्भाणां स्थिते आयुधानि उपयुज्यन्ति स्म समिधां स्थानीच च तिलवृक्षशाखादयः उपयुज्यन्ते स्म सृक्स्रुवादीनां निमित्तम् अयोमयानि पात्राणि उपयुज्यन्तेस्मा स्म ऋत्विजः सर्वे रक्तवस्त्रं धृतवन्तः आसन् जयसूचकः अग्निः धूमं विना ज्वलति स्म होमं कृत्वा इन्द्रजित् देवदानवराक्षसादीन् तर्पितवान् अनन्तरम् अदृश्यतां प्राप्तुम् समर्थम् रथम् आरुह्य ततः निर्गतवान् स च रथः श्वेतवर्णेन सूर्यः इव राजते स्म इन्द्रजित् अन्तर्हितः सन् रणरङ्गं गतवान् तत्र सः वानराणाम् मध्ये स्थितौ रामलक्ष्मणौ अभिज्ञातवान् ततः तयोः उपरि बाणवर्षणं कृतवान्

एवं कृते अपि इन्द्रजितः बाणानां कारणतः वानराणां पक्षे बहुधा हानिः जाता एतद् दृष्ट्वा लक्ष्मणः रामं पश्यन् महता कोपेन उक्तवान् अग्रज ब्रह्मास्त्रप्रयोगेन इदानीं सर्वान् राक्षसान् संहरिष्यामि इति तदा रामः निराकरणपूर्वकम् उक्तवान् लक्ष्मण एकस्य निमित्तम् एतस्मिन् लोके स्थितानाम् सर्वेषाम् राक्षसानाम् संहारः न उचितः इन्द्रजितः करवाव दिव्यास्त्राणाम् प्रयोगम् कृत्वा कार्यम् साधयाव इति अत्रान्तरे नूतनम् किञ्चित् उपायम् चिन्तयित्वा इन्द्रजित् युद्धभूमितः प्रतिगतवान् अल्पे एव काले मायासीताम् रथे आरोप्य प्रत्यागतवान् रामलक्ष्मणयोः च पुरतः तेषु भीतिः उत्पादनीया इति इन्द्रजितः चिन्तनम् आसीत् युद्धभूमिं प्रति पुनरपि आगतवन्तम् इन्द्रजितं दृष्ट्वा हनुमान् क्रुद्धः सन् उन्नतं पर्वतशिखरम् उत्पाट्य उन्नीय तदा सः रथे रुदती कृशाम् सीतां दृष्टवतः हनुमतः नेत्राभ्याम् अश्रूणि आगतानि सः दुःखविह्वलः सन् वानरान् पृष्टवान् इन्द्रजित् सीतां किमर्थम् अत्र आनीतवान् स्यात् इति एतस्य उत्तरं वक्तुं कोऽपि वानरः न शक्तवान् हनुमान् खेदेन उद्गेन च इन्द्रजितः उपरि आक्रमणं कृतवान् तम् अनुसरन्तः इतरे वानराः अपि अग्रे गतवन्तः वानरसेन यदा समीपम् आगता तदा इन्द्रजित् मायासीतायाः केशं मुष्ट्या गृहीतवान् विविधैः प्रकारैः ताम् पीडयितुम् उद्युक्तः अभवत् अपि ये नीच कीदृशम् कुकृत्य भवतः किम् वीरयोग्यम् कार्यम् वा एतत् अबलायाः उपरि हस्तम् प्रसारयतः भवतः कीदृशी लज्जाकरी प्रवृत्तिः एषा सीतायाः हानिम् कृत्वा किम् भवान् जीवेत् कदापि न अहम् भवन्तम् यमसदनम् प्रेषयिष्यामि लङ्कानगरीम् एव नाशयिष्यामि धिग्भवन्तम् इति क्रोधेन उक्तवान् इन्द्रजितः समीपम् राक्षससेना आगता राक्षसेनात् इन्द्रजित् हनुमन्तम् उद्दिश्य आये वानर एतस्याः सीतायाः निमित्तं खलु भवता रामेण सुग्रीवेण वानरसेनया च आगतम् भवताम् पुरतः एव मारयिष्यामि ततः रामं लक्ष्मणं सुग्रीवं भवन्तं द्रोहिनं विभीषणं च मारयिष्यामि स्त्री न मारणीया इति भवतः आशयः स्यात् किन्तु युद्धे शत्रुधैर्यनाशकानि सर्वाणि अपि कार्याणि युक्तानि एव भवन्ति इति उक्त्वा खड्गप्रहारेण मायासीतायाः कण्ठं कर्तितवान् ततः निकटाट्टहासं कृतवान् च एतम् अट्टहासं श्रुत्वा सर्वे वानरभटाः भीत्या ततः पलायितवन्तः तदा हनूमान् तेषां पलायनं निवारयन् मित्राणि भवतां प्रतापः शूरत्वं धैर्यं च कथं लुप्तम् शूराः कदापि रणरङ्गात् न पलायन्ते पलायनम् नितराम् अपमानकरम् किम् भवन्तम् वीराः न किम् भवताम्नाः जाताः आलम् धावनिना धैर्येण अग्रे सरन्तु इति उक्त्वा पुनरपि युद्धे प्रेरितवान् वानराणाम् अग्रणीः सन् हनुमान् राक्षसानाम् संहारम् कर्तुम् उद्युक्तः अभवत् राक्षसानाम् यमः आसीत् सः सः एकां बृहतीं शिलाम् उन्नीय इन्द्रजितः रथं लक्षीकृत्य क्षिप्तवान् किन्तु तावता इन्द्रजितः सारथिः युक्त्या रथं पार्श्वे नीतवान् अतः रथः तु न भग्नः किन्तु बहवः राक्षसाः मृताः अभवन् वानरवीराः अपि बहून् राक्षसान् धैर्येण मारितवन्तः

वयम् सीतायाः निमित्तम् एतावत् दूरम् आगतवन्तः किन्तु सा सीता एव इदानीम् अत्र नास्ति एवम् स्थिते किं युद्धेन राक्षसाः जीवन्तु मृताः भवन्तु वा किं तेन अतः इतः गत्वा रामं सुग्रीवं च सर्वं निवेद्य तयोः यथा आदेशः तथा करवाम इति

एतत् सर्वं हनुमतः साहसस्य फलम् इति चिन्तयित्वा जाम्बवन्तं प्रेषितवान् रामस्य आज्ञाम् शिरसावहन् जाम्बवान् हनुमतः साहाय्यार्थम् सेनया सह पश्चिमद्वारसमीपम् गतवान् किन्तु तावता प्रतिगमनं निश्चित्य हनुमान् ततः प्रस्थितः आसीत् सः भल्लूकसेनाम् जाम्बवन्तं च प्रतिगन्तुम् उक्तवान् अनन्तरं रामसमीपम् आगतवान् आश्रुपूर्णनेत्रः सः सगद्गदम् सीतासंहारवार्तां रामं निवेदितवान् एताम् वार्तां श्रुत्वा धीरः अपि रामः अधीरतां प्राप्य अधः अपतत् तद्दृष्ट्वा श्रुत्वा च सर्वे वानराः तत्र धावन्तः आगतवन्तः केचन सुगन्धजलसेचनेन रामं सचेतनं कृतवन्तः लक्ष्मणः रामम् आलिङ्ग्य सान्त्वनवचनानि उक्तवान् अग्रज भवान् धर्ममार्गम् अनुसरन् पितृवाक्यपरिपालनं कृतवान् राज्यं सिंहासनं राजभोगं च परित्यक्तवान् कैकेयीं दशरथं वा न निन्दितवान् एवम् बहुधा धर्मः आचरितः चेदपि भवतः कष्टपरम्परा न समाप्यते धर्मः भवन्तं न रक्षति अधर्मावलम्बी रावणः तु सुखेन तिष्ठति लोके धर्मस्य सदा पराजयः इति तावता विभीषणः रामलक्ष्मणयोः समीपम् आगतवान् इन्द्रजिता कृतम् मायासीतावधम् श्रुत्वा एव एते एवं दुःखिताः सन्ति इति ज्ञातवान् सः सः अग्रे गत्वा रामम् उक्तवान् राम सीतासंहारवार्ता सर्वथा मिथ्या सीता प्रत्यर्पणीया इति वचनम् तिरस्कृतवान् रावणः किम् सीतायाः वधम् अङ्गीकुर्यात् कदापि न इन्द्रजित् होमम् कृत्वा अपूर्वं सामर्थ्यम् प्राप्तुम् इच्छति होमसमये वानराः विघ्नम् कुर्युः इति आलोच्य मायासीताम् सृष्ट्वा संहृतवान् सः इदानीम् सः यागभूमौ अस्ति यदि तस्य यागः निर्विघ्नम् परिसमाप्येत तर्हि तम् देवा अपि न शक्नुयुः अतः इन्द्रजितः यागस्य समाप्तेः पूर्वम् एव अस्माभिः ससैन्यम् गत्वा आक्रमणम् करणीयम् कथमपि यागे विघ्नः उत्पादनीयः राम भवान् शुभवार्ताम् निरीक्षमाणः अत्रैव तिष्ठतु अस्माभिः सह लक्ष्मणम् प्रेषयतु वयम् सर्वे सम्भूय इन्द्रजितः यागे विघ्नम् उत्पादयिष्यामः ततः लक्ष्मणः तस्य संहारं करिष्यति इन्द्रजित् संहृतः चेत् रावणः सर्वथा शक्तिहीनः भविष्यति इति अनुवर्तते